ब्रह्मण्यान्दुर्भवति ओम सुमुखस्य गणन्तस्य कपिलो गजकन्नडः लम्बोदरस्य विकटो विघ्नराजो गणाधिपः धूम्रकेतुगणागच्छो बालचन्द्रो गजाननः द्वादशैतानि नामानि यः पठे शृणुयादपि विद्यारम्भे विवाहे प्रवेशे निर्गमे तथा संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते शुक्लाम्बरधरं विष्णुं स्तुतिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये तदेव लग्नं सुजनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं विबलं तदेव लक्ष्मीपते ते त्रिगुं स्मरामि ओम श्री लक्ष्मीनारायणाभ्यां नमः ओम श्री वाणीहिरण्यगर्भाभ्यां नमः ओम श्री सीतारामाभ्यां नमः ओम श्री वरुणदेवश्रेष्ठाभ्यां नमः ओम दुर्गायै नमः ओम गणपतये नमः ओम क्षेत्रपालाय नमः ओम वास्तुपुरुषाय नमः ओम मातृभ्यो नमः ओम पितृभ्यो नमः ओम गुरुभ्यो नमः ओम आचार्येभ्यो नमः ओम इष्टदेवताभ्यो नमः ओम कुलदेवताभ्यो नमः ओम ग्रामादिदेवताभ्यो नमः ओम सर्वेभ्यो देवेभ्यो नमः ओम सर्वाभ्यो देवताभ्यो नमः ओम सर्वेभ्यो ब्राह्मणेभ्यो नमः श्रीमद्गोदायनाराज्ञेभ्यो नमः प्रारम्भकालसुमुहूर्तमस्ति भवन्तो ब्रुवन्तो प्रारम्भकालसुमुहूर्तमस्तु आचम्य प्राणायामः नाभीशोधन प्राणायाम संकल्प लिया जिन्होंने संकल्प किया हाँ जी जाओ
नामस्य अद्य ब्रह्मणः द्वितीये प्रारब्धे श्रीहरेः श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतखण्डे भारतवर्षे महामेरोः सुदक्षिणे पार्श्वे गोदावरीनद्याः उत्तरे तीरे बौद्धावतारे रामक्षेत्रे शक्यपर्वते हिमालयपर्वते पञ्जाबप्रदेशे मोहालीनगर्याम् अस्मिन् वर्तमानकालव्यवहारिके प्रभवादि 60 संवत्सराणां मध्ये श्री क्रोधीनामसंवत्सरस्य उत्तरायणे वसन्तऋतौ माघमासे कृष्णे पक्षे अद्य त्रयोदश्यां सुकृतो वासरः वासरस्थो बुद्धवासयुक्तायाम् एवं गुणविशेषणविशिष्टायां पुण्यायां पुण्यकाले महापुण्यसुपदितो तच्छता ममोन्मात्ता समस्ता दुरदक्षयद्वारा श्री परमेश्वरः प्रीत्यर्थं श्री वेदविज्ञान विद्यापीठे विराजमानानां श्री श्री गुरूणां तथा आश्रमे अगामितानां सर्वेषां भक्तमहाजनानाम् अस्य यजमानस्य गोत्रोद्भवस्य जन्मनक्षत्रे रासो जातस्य जातायाः नामधेयस्य नाम्न्याः। तो भी आप सभी अपना गोत्र नक्षत्र राशि और नाम का स्मरण कर लीजिए। अगर नहीं पता हो तो कश्यप गोत्र शुभ नक्षत्र शुभ राशि फिर उसके पश्चात अपना नाम का स्मरण कर लीजिए। जो भी कामना हो मन ही मन प्रार्थना कर लें। सकुटुम्बस्य सपरिवारस्य क्षेमस्थैर्य विजयेभ्य अभयानन्द आयुः ऐश्वर्याभिवृद्ध्यर्थं धर्म अर्थ काममोक्ष चतुर्विधा पुरुष प्रसादसिद्ध्यर्थं ये ये ग्रहाः अरिष्टस्थानस्थिताः तेषां ग्रहाणां शुभ एकादश स्थानफल फलप्राप्त्यर्थं नाट्यश्रमार्गे क्रूरमहादशायां जनितजनिष्यमाना सर्वारिष्टनिवारणार्थं आदित्यादि नवग्रह ग्रहाणां तत्तथा ग्रहजालपीडा परिहारार्थम् अलक्ष्मी निवारणार्थम् अष्टलक्ष्मीस्थैर्यता सिद्ध्यर्थं देशविदेशेषु सनातनधर्म प्रचारकार्येषु यशोलाभप्राप्त्यर्थम् अवाहिता श्री सूर्यगणपत्यम्बिकासुविष्णुदेवता प्रीत्यर्थं पंचामृताभिषेकपूर्वका रुद्राभिषेकसहिता यावच्छक्ति ध्यान आवाहनादि षोडशोपचार पूजाराधनं च कारयिष्ये। ओम तत्सिद्धर्थं श्रीमन्महागणपति स्मरणं च कारयिष्ये। ओम। तो अभी संकल्प पूर्ण हो गया। जो भी कामना हो मन ही मन स्मरण करें। अभी आपके पास एक प्लेट जाएगा, उसमें उस पर अक्षत को अर्पण कर दीजिएगा। ओम तत्सिद्धर्थं श्रीमन्महागणपति स्मरणं च कारयिष्ये। ओम गणानां त्वा गणपतिं नमामहे कविं कवीनामुपवस्त्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पदानः सुन्दन्नो मृत्तिरसादनम्। ओम वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा भगवतार्चनम्। ओम कलहस्य मुखे विष्णुकण्ठे रुद्रसमास्तः मूले तत्प्रसिद्धो ब्रह्मा
रूपम पांचजन्याय विद्महे पद्मगर्भाय धीमहि तन्नः शंखः प्रचोदयात्। शंख प्रसविक्षिप्य पूजो उपकर्मं संप्रोक्ष्य देवस्य मध्यदि प्रोक्ष आत्मानं प्रोक्ष। ओम शंखमध्ये स्थितं तोयं ब्राह्मणं केशवोपरि अंगलग्नमनुष्याणां ब्रह्महत्याय अंगहेत। पुनः शंखे पूरयित्वा देवस्य दक्षिणदिग्भागे स्थापयेत्। ओम आत्मार्जनम् ओम यो वेदादौ सर्वप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रतिनिधिः परस्य महेश्वरः तस्य शिखाया मध्ये परमा आत्मा व्यवस्थितः स ब्रह्मता विश्वेन सोऽक्षरः परमेश्वरात्। ओमतलाय नमः ओम इतलाय नमः ओम सुतलाय नमः ओम तलातलाय नमः ओम महातलाय नमः ओम पातालाय नमः ओम भूर्लोकाय नमः ओम भुवर्लोकाय नमः ओम महर्लोकाय नमः ओम जनोलोकाय नमः ओम तपोलोकाय नमः ओम सत्यलोकाय नमः ओम चतुर्भुवनाधीश्वराय नमः मुखरश्चण्डेश्वराय नमः इति विसर्जयेत्। इत्यात्मार्जनम् ओममण्डपार्चनम् ओम यक्षेभ्यो नमः ओम अक्षेभ्यो नमः ओम अप्सरेभ्यो नमः ओम गन्धर्वेभ्यो नमः ओम किन्नरेभ्यो नमः ओम गोभ्यो नमः ओम देवमातभ्यो नमः मण्डाप्सदेवताभ्यो नमः। जलगन्धापूजां समर्पयामि अथ द्वारपालपूजां चकारयिषे। ओम पूर्वद्वारे द्वारस्यै नमः धात्रे नमः ओम दक्षिणद्वारे द्वारस्यै नमः चण्डाय नमः ओम पश्चिमद्वारे द्वारस्यै नमः जयाय नमः ओम उत्तरद्वारे द्वारस्यै नमः शङ्खनिलये नमः पुष्पनिलये नमः। द्वारपालपूजां समर्पयामि। आवाहनम् ओम भास्कराय विद्महे भास्कराय धीमहि तन्नो आदित्यः प्रचोदयात्। श्रीसूर्याय नमः आवाहयामि स्थापयामि पूजयामि। ओम ये अनन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। श्रीमन्महागणाधिपतये नमः आवाहयामि स्थापयामि पूजयामि। ओम कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात्। श्रीदुर्गाय नमः आवाहयामि स्थापयामि पूजयामि। ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। आवाहयामि स्थापयामि पूजयामि। ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ब्रह्ममहाविष्णवे नमः आवाहयामि स्थापयामि पूजयामि। आवाहिता श्रीसूर्यगणपत्यम्बिका विष्णुदेवताभ्यो नमः। ओम ध्यायामि ध्यानं समर्पयामि। आवाहयामि रत्नमयं सिंहासनं समर्पयामि। पादारविन्दयोः पाद्यं समर्पयामि। मुखारविन्दयोः आत्मन्यं जलं समर्पयामि। ओम क्षीरे सोमाय नमः सोमम् आवाहयामि स्थापयामि पूजयामि। ओम क्षीरे सोमाय नमः सोमम् आवाहयामि स्थापयामि पूजयामि। विघ्नेवाय नमः आवाहयामि स्थापयामि पूजयामि। विघ्नेरवे नमः रविम् आवाहयामि स्थापयामि पूजयामि। मन्निविश्वेभ्यो देवेभ्यो नमः विश्वान् देवान् आवाहयामि स्थापयामि पूजयामि। ओम शक्रायां पवित्रे नमः अभिधानम् आवाहयामि स्थापयामि पूजयामि। अवाहिता पंचद्रव्यदेवताभ्यो नमः जलगन्धापूजा। ओम आपोषिस्थानयो भूतानां भूतेदानां महेरणानां यक्षाणे योगत्वता मूर्तसत्याहारे नमः। उदपीरिकमाकलाभासुमा अदितिकलामहोय
योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो गणादेयं गुरुमौत्याद्यवरणादेयं स्तरनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुध्वम् एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपं बिन्दुरुत्तररूपं नागत्सन्धानं सगुंहिरागन्धिः सैषा गणेशविद्या गणऋषिः निजद्गायत्री छन्दः श्रीमन्महागणपतिर्देवता ॐ गङ्गणपतये नमः ॐ एकादन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् ॐ एकदन्तं चतुर्हस्तं पासनं कुशाधारिणं वरदं च वरदं हस्ते बिभ्राणं शकध्वजं रक्तमलमोदरं सूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिखिताङ्गं रक्तपुष्पैस्तु पूजितं भक्तानुकम्पितं देवं जगत्कारणमच्युतम् आविर्भूतं च तिष्ठादौ प्रजते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रजापतये नमस्ते स्तुलम्बो दराय एकदन्ताय एकदन्ता ॐ नमो व्रातपतये नमो गणपतये नमो प्रजापतये नमस्ते स्तुलम्बो दराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्री वरदमूर्तये नमो नमः येन सर्वशीर्षयोधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नेर्नवाधते सुरसुखमेधते स पञ्चमः पापात् प्रमुच्यते सायमधीयानो दिवस्कृतं पापं नाशयति प्रातरधीयानो रात्रितं पापं नाशयति सायं प्रातःपञ्जानो पापो भवति धर्मार्थकामोक्षं च विन्दति इदं सर्वशेषं शिष्याय नदेयं यो विमोहारास्यते समापेयां भवति सहस्रावद्यै कामनधीते तं तमनेन साधयेत अनेन विन्दतीश्वराग्नि भवति तदत्यामनसञ्जपदे शविद्यावान् भवति सर्वनवाक्यं ब्रह्माद्यावरणं विद्याग्निविवेदितदात् नेतेयो दूर्वाङ्गरीयते स वैष्णवमो भवति यो राजेरीयते शैशवान् भवति समेधावान् भवति यो मोदकसहस्रेण यति समान् शुक्लमाप्नोति यस्ताद्यस्तमिद्धर्यति स सर्वल्लभते स्तौ ब्राह्मणस्मिग्राह्यवासुदेवतस्मै भवति सूर्यग्रहे मानद्यामतिमासुगवाजत्वा सिद्धमित्रो भवति महाविघ्नात् मुच्यते महादोषात् मुच्यते महाप्रत्यवायात् मुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवं वेद विद्युपनिषदा ॐ शान्ति शान्तिः ॐ अस्य श्रीरुद्रस्य प्रश्नस्य अनुष्टुप्छन्दः अघोर्षिः अमृतानुष्टुप्छन्दः श्रीशङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः स एष परममृत्युञ्जयब्रह्मरुद्रो देवता अग्नेर्मिष्टकायां सकलस्य रुद्राध्यायस्य रुद्रो देवता एकाकायतरी छन्दः तिष्ठः पङ्कजः अत्यो परमेश्चेषे जगति छन्दः अस्माकं सर्वेषां पापक्षयार्थे न्यासे विनियोगः अग्निहोत्राग्ने मुष्टाभ्यां नमः ॐ दशपूर्णमास्याग्ने निर्णीभ्यां नमः ॐ चातुर्मास्याग्ने मध्यमाभ्यां नमः ॐ निरुद्धवृन्दाग्ने नामिकाभ्यां नमः ॐ ज्योतिष्ठात्मने कनिष्ठिकाभ्यां नमः ॐ सर्वप्रतवात्मने करफलवरुष्टाभ्यां नमः ॐ अग्निहोत्रात्मने नमः ॐ दशपूर्णमास्यात्मने शिरसे स्वाहा ॐ चातुर्मास्यात्मने शिखायोषट ॐ निरुद्धवृन्दात्मने कवचाय ॐ ज्योतिष्ठात्मने निरुद्रायुषट ॐ भूर्भुवस्वरोमधिकबन्धः ध्यानम् ॐ
चन्द्रो विषिञ्चे शिवम् ब्रह्माण्डव्याप्तदेहा भद्रमा भासमाना भुजङ्गैः कण्ठे कालाकवर्गा सस्कला दण्डकोदण्डहस्ता रक्षारुद्राक्षमाला प्रकटिभवासाम्भा मूर्तिभेदाः रुद्रा शुद्धसोक्तप्रकटिभवान् प्रयच्छन्तु सौख्यम् कैलासस्थले वन्दे शङ्करस्य शिवालये देवतास्तत्रमोदन्ते तन्मे मनः शिवसङ्कल्पमस्तु ॐ शुद्धस्फटिकसङ्काशं सत्यविद्याप्रदायकं शुद्धं पूर्णं चिदानन्दं सदा शिवहं भजे ॐ सञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे यतश्च मे भवश्च मे द्रविणञ्च मे यन्ताच मे धर्ताच मे क्षेमश्च मे दुतिश्च मे विश्वञ्च मे महश्च मे वंशिश्च मे ज्ञातश्च मे दोश्च मे प्रदोश्च मे क्षीरञ्च मे विरक्तं अवतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवायुश्च मे दीर्घायुश्च मे नन्तञ्च मे वयुश्च मे सुमञ्च मे वेदञ्च मे भूताच मे विनञ्च मे ओमिरादे बहोर्मनयज्ञनिर्बृहत्पदरुक्तावदानसंसनिष्वे देवा सूक्तवादपृथिविमातर्मामायुन्ते मरुदनिष्ये मरुदनिष्ये मधुवक्ष्याय मधुवदिष्याय मधुवदिष्याय मधुवदीन् देवेभ्यो वाचमुद्यासं शोषेण्या मनुष्येभ्यस्तन्मा देवा मधुशोभाये पितरोनुमदन्तु ॐ शान्तिः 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 ॐ नमो भगवते रुद्राय ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यमभूतो दैषवे नमः नमस्ते त्रिजन्मने बाहुभ्यामपते नमः या तैषुष्यतमा शिवं बभूवते धनुः शिवा सरव्याय तवतया नो रुद्रमिडया याते रुद्रशिवा तनूरघोरापः प्रकाशनीतया नस्तन्वासन्तमया गुरुशन्ता विराकशेयानुसङ्गरसन्तहस्ते विभर्षस्तवे शिवाङ्गरित्रतां कुर्मानमुंसे पुरुषञ्जगता शिवे नमतता त्वा गिरिशाच्छावदामसि यथा न सर्व निर्मनासताभ्यवोदति भक्ता प्रभमोदैभ्यो विसकाहेकच्च सर्वाण्यं भजन् शरच्चयाधान्यः सुजस्ताम्रोहणमभ्युस्तु मङ्गलः यक्षेमानो रुद्रा भवितो दिक्षुसुता सह शशो वैशाकुम्भेडैमहे असौ यो वसत्पतिनीलग्रिगोपिलोहितः उदैनं गोपाभिरन्नः उदैनं विश्वाभूतानि विष्टोमिडयादिनः नमोऽस्तु नीलग्रीवाय शास्त्राक्षायमीषुषे अथो यस्य त्वा मोहन्तेभ्यो परन्नमः प्रमुञ्चधन्योरात्मयोग्यान्याश्च हस्तैषवः पराता भगवो अवदत्तदनुस्तमो सहस्राक्षरसदे निशील्य सल्यामामुखासुवनः सुमनः भवाभिजन्यनुःखपर्दिनो विसर्गो बाणवामुत्पुतानेनन्यस्य आरुरस्य निषङ्गतिः याते हेतिर्मीदुष्टमहस्ते बभूवते धनुः त्वयास्मान् विश्वक्ष्मया परिभुजा ॐ श्रीशम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकाराय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाञ्चपतये नमो नमो भिक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय कृषिपते पतीनां पतये नमो नमो बभ्रुषाय व्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्ये जगतां पतये नमो नमो रुद्राय ददाविने क्षेत्राणां पतये नमो नमः स्तोताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षानां पतये नमो नमो मन्त्रिणे वाणिजाय रक्षाणां पतये नमो नमो भुवन्तये वायुस्थिताय औषधीनां पतये नमो नमोच्चेर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमो कृष्णवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निर्व्याधिनाभ्याजनीनां पतये नमो नमो उभा
नाम पतये नमो नमो निषङ्गिन श्रीमते तस्तराणां पतये नमो नमो वञ्चते परिमन्तते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो शिखायभ्यो दिगागुन्दभ्यो मुष्कतां पतये नमो नमो सिमभ्यो नर्कन्तर्कन्तानां पतये नमो नमो घोषाय कन्यते पत्तीनां पतये नमो नमो कुञ्चानां पतये नमो नमो श्रुभ्यो धन्म युभ्यश्च वो नमो नमः तन्यमाने भक्तदाने भ्यश्च वो नमो नमः आयच्छभ्यो मृतृभ्यश्च वो नमो नमो सपद्भ्यो विद्यद्भ्यश्च वो नमो नमः आशीनेभ्यश्चया अनेभ्यश्च वो नमो नमो सपद्भ्यो दाग्रद्भ्यश्च वो नमो नमः स्पृष्टभ्यो रावद्भ्यश्च वो नमो नमः सभाभ्यः वो नमो नमो स्वेभ्यो असपतिभ्यश्च वो नमः नमः आद्यादिनेभ्यो विद्यन्तेभ्यश्च वो नमो नमो वनाभ्यश्च फलेभ्यश्च वो नमो नमो वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महाभ्यः चिल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च नानेभ्यश्च वो नमो नमः क्षत्रिभ्यश्च वो नमो नमो तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मालेभ्यश्च वो नमो नमः पुंजिष्केभ्यो निषादेभ्यश्च वो नमो नमः श्रीभ्यो धर्मकृद्भ्यश्च वो नमो नमो मृगभ्यस्वनिभ्यश्च वो नमो स्वभ्यस्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवादिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः साक्षाद्गन्मने च नमो गिरिशाय च दृष्टाय च नमो मे धृष्टमाय च शुपते च नमो हस्वाय च वामनाय च नमो विहते च वर्षीयते च नमो वृद्धाय च समृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाधिराय च नमः शीघ्रियाय च शेभ्याय च नमः तावसान्याय च नमो तस्याय च द्वेभ्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमो अजाय च परजाय च नमो मध्यमाय च अपकल्पाय च नमो जगन्याय च बुद्धियाय च नमसो व्याय च त्रिशर्याय च नमो याम्याय च क्षेम्याय तुल्याय च कलयाय च नमस्लो त्याय च अवधान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषे नाय च अश्वत्थाय च नमः सूराय च विन्धते च नमो वर्मिणे च वरुधिने च नमो बिल्बिने च कवतिने च नमः सुताय च सुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धिष्णवे च प्रमुषाय च नमो दूताय च प्रहिताय च नमो निरङ्गिने च स्मृते स्मस्तीक्ष्णे च वेदाधिने च नमः स्वायुधाय च धन्वने च नमः श्रुत्याय च पथ्याय च नमः काप्याय च नीप्याय च नमः शोद्याय च नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईर्ध्याय च दप्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्काय च पशुपतये च नमः उग्राय च भीमाय नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हमीयते च नमो वृक्षे भ्यो हरिकेशेभ्यो नमस्काराय नमः सम्भवे च भजो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवकराय च नमः कीर्त्याय च कूल्याय च नमः भाग्याय च भाग्याय च नमः स्वतरणाय सोत्तरणाय च नमः भाग्याय च राज्याय च सत्याय च प्रेम्याय च नमः निकत्याय च प्रवाह्याय च नमः हिरण्याय च प्रपथ्याय च नमः पिगुंसिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय वेत्याय च नमः कल्प्याय च गेत्याय च नमः गेत्याय च नमः काट्याय च परेष्ठ्याय च नमो वित्याय च वित्याय च नमस्कल्प्याय च नमो गेत्याय च काट्याय च परेष्ठ्याय च नमो हृदयाय च निवेष्ट्याय च नमः पामुसव्यात्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय
भक्तिगतेभ्यो देवानागुं हृदयेभ्यो नमो भक्तेभ्यो नमानि भक्तेभ्यो नमानि भक्तेभ्यः द्रापे अन्नदस्पते दरिद्रन्नीललोहिता येषां पुरुषाणां पशूनां नारेर्नारोमो येषां किञ्चनाममता या वैरुद्रशिवा तनो शिवा विश्वाः वेषजे शिवा रुद्रस्य वेषजीतया नो मृड जीवसे इमां रुद्राय प्रसे कवर्दिने जयद्वीराय प्रभरामहे मतिम् यथा नस्ममसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननादं मृडानो रुद्रनो मयस्कृति क्षयद्वीराय नमसा विधेमते यच्छन्तयोष्टमनुराधये पितारस्यामरुद्रप्रणीतो मानो महान्तमतमानो अर्कभटं मानसमानक्षितं मानो वदे पितरन्नोतमातरं प्रियामानस्तनवो रुद्ररीरिषः मानस्कोकेतनये मानायुष्मानो गोष्ठमानो अश्वेश्वरीरिषः वीरान्मानो रुद्रभाविनो वदेरहुष्पन्तो नमसा विधेमते आरात्ते गोग्नपुरुषग्ने क्षयद्वीराय नमस्मे जयस्तु रक्षातनो अभिदेव ब्रोक्षिदासनमयच्छन्तु वरहाः सुतिष्ठुतं रत्सदेवानं मृगण्डिवं वहतु मुद्रं मृडादरुद्रस्तवानो अन्यन्ते सुसेनाः परिणवरुद्रस्य हेतृविनकुरुद्रघायोः अवस्थिरामलवद्भतनुष्वमेढोत्तोपायनया नीरुष्णमज्योतनशोनसुमनाभवा परामे विख्यातिभागत्कुन्मदानादपिनागमभ्रतावये विग्रहविलोहित नमस्ते स्तुपवा यास्ते साधनं हेतयोनिसुताः स्वास्वांशसदाबाहोत्वहेतयः तासामीशानुभवपराते नामकाकृते सहस्राणि सहस्रोय रुद्रादिभूम्याः देशाकं सहस्रयोजने वदन्तानि जन्मति नीलग्रीवादिकण्ठाः सर्वादक्षमातराः नीलग्रीवा सिद्धिकण्ठादिवकं रुद्रापश्रुताः ये वृक्षस्पिञ्जरा नीलग्रीवादिलोहिताः ये भूतानामलिप्तयो कृषिकाचक्रवर्तिनः ये अन्यसिद्धपात्रषुतोजान ये पदामुग्धा ये तीर्थादिश्रिकावन्तो निजङ्गिनः य एतावन्तश्चभोयागं प्रापितस्थिरे तेषां सहस्रयोजने वदन्तानि तन्मषि नमो रुद्रेभ्यो ये पृथिव्यायेऽन्तरिक्षे दिव्येषामन्नन्मावंशवस्तेभ्यो दशप्राजद्धदक्षिणादप्रते चर्दशोदे चर्दशोद्वास्तेभ्यो नमस्ते नोमिनयुते विस्मयस्य नोद्वेषियं बोधं वेददामि ॐ त्र्यम्बकं जगन्नपृष्टिवदनं उर्वारुकमिमन्तनां यो रुद्रोऽग्नयोत्सो रुद्रो विश्वाभवनागस्तस्मै रुद्राय नमोऽस्तु नमस्तु तन्मायो विश्वसक्षजभेषस्य यक्ष्वा महेशो मनसाय रुद्रन्नमो हृदयवसुरन्वस्य अयं मे अस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिमर्शनः ये ते सर्वमेकं पाशान्त्योमध्यायन्तवे तान्यज्ञसमाय सर्वान् वयामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां रुद्रो मा विशान्तकः तेनान्नेनान्प्यायस्व सदा शिवो ॐ अग्ना विष्णु सदोषसेनावदन्तवाङ्गिरः दुन्नेर्वादे विरावतन् वादस्तमे शवस्तमे प्रतिष्ठमे पुष्टिष्ठमे दीर्घिष्ठमे पुण्डुष्ठमे स्वरस्तमे श्लोकस्तमे श्रावस्तमे सुतिष्ठमे ज्योतिष्ठमे सुवस्तमे प्राणस्तमे वानस्तमे ध्यानस्तमे हुत्तमे चित्तन्तमादेकञ्चमे वाक्तमे मनस्तमे चक्षुस्तमे श्रोत्रञ्चमे नक्षस्तमे वरन्तमोदस्तमे सहस्तम आयुष्टमे धरातम आत्मातमे धनुष्टमे सर्वतमे वर्मतमे इन्द्राणितमे स्थानितमे परोगुंतमे शरीरानितमे ज्येष्ठन्तमादित्यन्तमे मन्निष्टमे वामस्तमे हस्तमे हस्तमे क्षेमातमे महिमातमे वरिमातमे प्रणिमातमे वस्मातमे द्राहुयातमे वृद्धन्तमे वृद्धुष्टमे सत्यन्तमे सद्दातमे जगत्तमे धनन्तमे वशस्तमे कृषिष्टमे क्रीडातमे मोदन्तमे दातन्तमे धनिष्यमानन्तमे सूक्तन्तमे सुतन्तमे वित्तन्तमे
वेद्यन्तमे भूतन्तमे भविष्यन्तमे सुनन्तमे सुपतन्तमर्धन्तमर्धन्तमे पुත්තन्तमे तुत्यष्टमे मतिष्टमे सुमतिष्टमे ओम सन्तमे मयस्तमे प्रियन्तमे कामस्तमे कामस्तमे सौमनपस्तमे भद्रन्तमे जयस्तमे यतस्तमे नरस्तमे सुविनन्तमे यत्तातमे दत्तातमे क्षेवस्तमे दुतस्तमे विश्वस्तमे महस्तमे संवृत्तमे ज्ञातस्तमे नोत्तमे प्रकोत्तमे तीरस्तमे लयस्तमवसन्तमे मृतन्तमे यक्ष्मन्तमे नामयस्तमे जीवारुस्तमे ध्यायस्तमे मित्रन्तमे वयन्तमे सुनन्तमे ध्यानन्तमे सूतातमे सुदिनन्तमे ऊर्जमे शून्यतातमे पयस्तमे रतस्तमे घृतन्तमे मृतमे शक्तिष्टमे सपेदिष्टमे शिष्टमे विष्टिष्टमे चैतन्यमोद्यन्तमे वैष्टमे राजस्तमे पुष्टन्तमे पुष्टिष्टमे विभुतमे प्रभुतमे बहुतमे भोजस्तमे पूर्णन्तमे पूर्णतरन्तमे चतिष्टमे भुजास्तमे नन्तमे षष्टमे वीरयस्तमे यावास्तमे मासास्तमे विरास्तमे मुद्रास्तमे कल्पास्तमे गोधूमास्तमे असुरास्तमे प्रियङ्कवस्तमे नवस्तमे श्यामाकास्तमे नीवारास्तमे अस्मातमे मृत्तिकातमे जयस्तमे पर्वतास्तमे स्कतास्तमे वनस्पतयस्तमे हिरण्यन्तमे यस्तमे श्रीसन्तमे परुष्टमे श्यामन्तमे रोहन्तम अग्निष्टमापस्तमे विरुदस्तमोसदयस्तमे कृष्णपत्तन्तमे रिष्टपत्तन्तमे ग्राम्यास्तमे वसवारण्याश्च यज्ञेन कलबन्धामुत्तन्तमे वित्तिष्टमे भूतन्तमे भूतिष्टमे वसतमे वसुतिष्टमे कर्मतमे शक्तिष्टमे अर्थस्तमे एमस्तमे तिष्टमे गतिष्टमे अगनिष्टमेन्द्रस्तमे सोमस्तमेन्द्रस्तमे सरस्वतीतमेन्द्रस्तमे बृहस्पतिष्टमेन्द्रस्तमे मित्रस्तमेन्द्रस्तमे वरुणस्तमेन्द्रस्तमे कृष्णातमेन्द्रस्तमे धातातमेन्द्रस्तमे विष्णुस्तमेन्द्रस्तमे स्नौतमेन्द्रस्तमे भरतस्तमेन्द्रस्तमे विश्वेतमे देवान्द्रस्तमे पृथिवीतमेन्द्रस्तमे तरिक्षन्तम इन्द्रस्तमे द्यौष्टमेन्द्रस्तमे दिशस्तमेन्द्रस्तमे मूर्धातमेन्द्रस्तमे प्रजापतिष्टमेन्द्रस्तमे अघोषस्तमे रश्मिष्टमे लाभस्तमे धिपतिष्टमोपागुंसुष्टमेऽन्तर्यामस्तमेन्द्रवायोस्तमे मैत्रावरुणस्तमाश्नस्तमे प्रस्थानस्तमे शुक्रन्तमे मन्तीतमाग्रहणस्तमे वैश्वदेवस्तमे ध्रुवस्तमे वैश्वानरस्तमे ऋतुग्रहास्तमे तिग्राह्यास्तमेन्द्राग्नस्तमे वैश्वदेवस्तमे मरुत्तुतीयास्तमे हेन्द्रस्तमादित्यस्तमे सावित्रस्तमे सारस्वतस्तमे पूष्णस्तमे पात्नीमतस्तमे हार्यो जनस्तमे इदमस्तमे बर्हिष्टमे वेदिष्टमे वृष्णियास्तमे तमसास्तमे ग्रावानस्तमे तनवस्तमुपरवास्तमे ऋषवनेतमे द्रोणकलशस्तमे वायुव्यानितमे पूतविष्टमानवनीयस्तम आग्निः ध्रन्तमे निधानन्तमे क्रियास्तमे षडस्तमे पुरोरासास्तमे वृतस्तमे शुकाकारस्तमे अगनिष्टमे गर्मस्तमे कस्तमे सूर्यस्तमे प्राणस्तमे स्वमेधस्तमे पृथुवीतमे दितिष्टमे द्यौष्टमे सत्वरीरङ्गुलयोतिषस्तमे यज्ञेन कल्पन्नामृष्टमे सामतमे स्तोमस्तमे निष्टमे दीक्षातमे तपस्तमर्तन्तमे अभृतन्तमे होरात्रयोष्ट्यामृधन्तरे तमे यज्ञेन कल्पयताम् ओम गर्भात्समे वत्सातमे प्रविष्टमे त्ववीतमे नृत्यवाच्यमे नृत्योहितमे पञ्चाविष्टमे पञ्चावीतमे त्रिवतत्तमे त्रिवत्तातमे तुभ्यवात्तमे तुभ्यो हेतमे पष्टवात्तमे पष्टोहितमोक्षातमे वसातमर्षवस्तमे देहत्तमे नट्वात्तमे देवृष्टम आयुर्यज्ञेन कल्पतामपानो प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पतां ध्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां वाक् यज्ञेन कल्पतामात्मा यज्ञेन कल्पेताम् ओम एकादशमे तिस्रस्तमे पञ्चतमे सप्ततमे नवतमे एकादशतमे त्रयोदशतमे पञ्चदशतमे सप्तदशतमे नवदशतमे एकविंशतितमे
क्षिपतिश्च ओमिडा देवहोर्मनुजगृहस्पतिरुक्थावदानिशंसदिष्वे देवासूक्तवादपृथिविमातर्मामाहिपुंसे मधुदनिष्ये मधुदनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुवते देवेभ्यो वाचमुद्यासं शोषेण्याः मनुष्येभ्यस्तं मा देवा शोभाये पितरो नमन्तु ओम अग्निहोत्रात्मनिलयाय नमः ओम दशपूर्णमास्यात्मनिरसे स्वाहा ओम चातुर्मास्यात्मने शिखाय उषटा ओम ऋतुसुन्धात्मने कवचाय उम ओम ज्योतिष्ठात्मने निद्राय उषटा ओम भूर्भुवस्वरोमधिकबन्धः ध्यानम् ओम शुद्धस्फटिकसङ्कासं शुद्ध्यविद्याप्रदायकं शुद्धं पूर्णं चिदानन्दं सदाशिवं भजे ओम जातवेदशेषनवामसोमरापि यतो निदः विवेदः सनः परदुर्गा विश्वाक्षामद्देवोदृगात्यग्निः तामग्निवर्णां तपसा ज्वलन्ते वैलोचने कर्मफले विशिष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसुतरसे नमः अग्ने त्वं कारयानभ्योऽस्मान् स्वस्ति पृथुर्गान् विश्वाः कोश्च पृथिवी बहुरान उर्वी भवातो आयतनयाय संयोः विश्वानि नो दुर्गः जातवे दशनन्दवा दुर्गादिवर्षे अग्ने कृमणरागणानोऽस्माकं बोद्धविता तनूनां कृतानादित्यगुं सहमानमुग्नमग्निगुं हुवेव परमाधस्तात् सनपृथुर्गान् विश्वाक्षामद्देवो दुर्गात्यग्निः प्रत्नोषि कमेभ्यो अक्वरेस्नाश्च होता नभ्यस्तसत्से स्वाञ्चाग्ने तन्नो विप्रयस्वासो भगवायस्व गोविष्णु योनिषिकृन्तवेन्द्रो विष्णु प्रणुसञ्जरेम नागस्य विष्णुर्मुसादो वैष्णवे लोक इहमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् ॐ शान्तिः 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 ॐ सं समिद्यवशेषन्नग्ने विश्वानर्यः हिरस्पते सनद्यशेषनो वसून्यावरा संगच्छध्वं संवरध्वं सम्मोहनां सिजानत देवाभागन्यथा पूर्वे सजानाना उपासते समानमन्त्रसमानिः समानमन् उपसर्गाः समानमन्त्रविसमानः येषाम् ॐ नमो ब्रह्मणे नमोस्तग्नये नमः पृथिव्यै नमः ओषधेभ्यः